हरिः ॐ इदं विष्णुर्बीजकरवेतरेधानि दधे परं समूढमस्यापाग्गुसुरे स्वाहा विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोरध्रुवोऽसि वैष्णवमसि विष्णवे तवा सशङ्कचकरं सकिरीटकुण्डलं सपीतवसरं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि त्वाङ्गन्धर्वा अखनौ स्वामीन्द्रस्त्वां बृहस्पतिः त्वामुखदे सुमूराराभ्यवान्यक्ष्मा दमुच्यत चन्दनं समर्पयामि अक्षण्णमे मदन्तैषवप्रिया अधूखत अस्तु खत स्वभानवो विप्रानविष्टयामते जोजान्वेन्द्रते हरे चन्दनस्योपरि अक्षदान् समर्पयामि अहिरिव भोगैः पर्जेति वा कुञ्जाया हेतिम्बरिबाधमानः हस्तगणोऽप्यवाभ्यूनान् विद्वान् पुमान् पुमाग्गुसं परिपातु विश्वतः हरिद्रा कुङ्कुमाक्तसौभाग्यमङ्गलद्रव्याणि समर्पयामि ओखदेः प्रतिमोदध्वं मुखभवतेः प्रसूवरेः अशवा इव सजितवरेर्बेरुदाः पारैष्णवाः ऋतुकालोद्भवानि पुष्पाणि समर्पयामि सायंकाले नैवेद्यं निवेदयामि।